नमस्ते। प्रार्थनया वयम् आरम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला, या शुभ्रवस्त्रावृता, या वीणावरदण्डमण्डितकरा, या श्वेतपद्मासना, या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता, सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमाम् आज्ञां जगद्व्यापिनीं, वीणापुस्तकधारिणीम् अभयदां चाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं, पद्मासने संस्थितां, वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये, जगतः पितरौ वन्दे पार्वती परमेश्वरौ। पार्वती परमेश्वरौ। आगतानां समेषां स्वागतं करोमि। सम्प्रति महाकवेः कालिदासस्य प्रथमसर्गस्य अध्ययनं प्रचलन् अस्ति। गतवर्गे अस्माभिः 63तमः श्लोकस्य तथा 64तमः श्लोकस्य अध्ययनं कृतं। पुरुषायुषजीविन्यो निरातङ्का निरीतयः, यन्मदीयः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम्। संतान इच्छया सुदक्षिणा दिलीपौ कुलगुरोः वसिष्ठस्य आश्रमं प्रति गच्छतः यदा आश्रमे सम्प्रान्ते वसिष्ठः दिलीपं पृच्छति, कुशलमङ्गलं, राज्ये अस्ति न वा। पञ्चभिः श्लोकैः दिलीपः तस्मै वसिष्ठाय उत्तरं ददाति यत् भवती सती मम राज्ये सर्वे निरातङ्काः निर्भयाः सन्ति। तेषु कोऽपि आपदः नास्ति। पुनश्च मनुष्येभ्यः तथा देवीभ्यः समागतानां निवारयिता भवान् एव अस्ति। अनेन मम प्रजाः सुखिनः सन्ति। पुरुषायुषजीविन्यो इत्युक्ते शतवर्षाणि योग्य मम प्रजाः जीवन्ति। परन्तु केवलं जीवनम् इति न, शतवर्षाणि सर्वाः जीवन्ति, परन्तु निरातङ्काः भूत्वा जीवन्ति। निरीतयः प्रकोपेभ्यः मुक्ताः जीवन्ति इति आवश्यकम्। एतस्य सर्वस्य कारणं किं? भवान् एव। भवतः ब्रह्मवर्चसम् एव तस्य कारणम् इति दिलीपः वदति। पुनः 64तमे श्लोके दिलीपः वदति, त्वयैवैचिन्त्यमानस्य गुरुणा ब्रह्मयोनिना, सानुबन्धः कथन्न स्युः संपदो मे निरापदः। त्वया एवं चिन्त्यमानस्य, मम सर्वदा क्षेमकुशलं चिन्त्यमानस्य मम स्क्रीन न दृश्यते। मया किमपि न शेर् कृतं भगिनी, चिन्ता मास्तु। आम् आम् आम्। त्वया सदैव एवं चिन्त्यमानस्य निरापदः मम सम्पदः अविच्छिन्नः किमर्थं न भवेयुः? निश्चयेन भवेयुः। यतो हि देवेभ्यः समागतानां मनुष्येभ्यः समागतानाम् आपदां रक्षकः त्वमेव असि इति दिलीपः वदति। एतावत् पर्यन्तम् अस्माभिः पठितम्। इदानीं 65तमः श्लोकादारभ्य 3 श्लोकान् वयं पठिष्यामः।
शेयर करोमि अहम्। दृश्यते वा? आम् आम्। इदानीं दिलीपः स्वस्य आगमनं कथं भवति एतस्य कारणं वदति। मम राज्ये सर्वं कुशलम् अस्ति, अहं कुशली अस्मि, परन्तु एतस्यां तव वध्वां सन्ततिः नास्ति। अतः मया सदृशी प्रजा मया न दृष्टः। अतः मेदिनी इत्युक्ते पृथ्वी, ईदृशी पृथ्वी रत्नसुः अपि, रत्नसुः इत्युक्ते रत्नगर्भा, रत्नानि सूयते सा रत्नगर्भा, रत्नदात्री पृथ्वी, पुनश्च सद्वीपा, द्वीपेन सह वर्तमाना इयं पृथ्वी मह्यं न रोचते। परन्तु केन कारणेन न रोचते? मम पुत्रश्रीः नास्ति। अन्यात् श्रीः रत्नश्रीः अस्ति, अन्यानि सर्वाणि सम्पदः अस्ति, परन्तु पुत्रश्रीः नास्ति। सन्ततेः अभावात् अहम् एतान् विषयान् अहम् अनुभोक्तुं न शक्नोमि इति कवि दिलीपः वदति। श्लोकं पठामः। किन्तु वध्वान्तवैतस्यामदृष्टसदृशः प्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। किन्तु वध्वान्तवैतस्याम् अदृष्टसदृशः प्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। अवति साधारण रूपेण अवति इति क्रियापदस्य अर्थः भवति रक्षति, परन्तु अस्मिन् श्लोके अवति इत्युक्ते न तोषयति, न प्रीणाति इति अर्थः। मेदिनी इत्युक्ते पृथ्वी, इयं पृथ्वी मां न अवति। कीदृशं मां न अवति? अदृष्ट सदृष्ट प्रजं मां न अवति। येन सदृशी प्रजा न दृष्टः ताम् अहं तादृशम् अहं मां न अवति। कीदृशी मेदिनी अस्ति अत्र? रत्नसुः, रत्नानि सूयते, रत्नगर्भा, रत्नदात्री अपि मेदिनी न रोचते। पुनः सद्वीपा, द्वीपेन सह वर्तते अथवा द्वीपेन सह वर्तमाना इयं पृथ्वी मह्यं न रोचते। भवन्तः द्वीप इति जानन्ति खलु? भूविभागः अस्ति, अनन्तरं परितः समुद्रः अस्ति, ऐलैण्ड् यदा वदामः। तस्मिन् समये भूभागः, विशाल भूखण्डस्य दिलीपः राजा आसीत्, तथापि समुद्रे द्वीपाः आसन्। ते द्वीपाः अपि अधिकारे, दिलीपस्य अधिकारे एव आसन्। अतः द्वीपेन सह वर्तमाना रत्नसुः अपि मेदिनी मह्यं न रोचते। केन कारणेन न रोचते? मम सकाशं पुत्रश्रीः नास्ति। सन्ततेः अभावात् मह्यं किमपि न रोचते। तो एतस्यां मम सदृशी मया पुत्रः न दृष्टः, तादृशं मह्यं न रोचते इति कविः वदति। श्लोकस्य अर्थः सामान्य इयम् अस्ति। अनन्तरं वयं पठामः एकवारं। किन्तु वध्वान्तवेतस्याम् अदृष्टः सदृशः प्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। का वदति? को वदति वा? अहं वदामि। आदौ दक्षा भगिनी वदतु, अनन्तरं सत्यामूर्ति भगिनी वदति। किन्तु वद्वत्तवेश्याम श्याम श्याम अदृष्ट अदृष्ट सदृष्ट प्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी।
पुनः एकवारं गायतु भगिनी, मया न श्रुतं सम्यक् रीत्या। किन्तु वध्वान्तवेतस्याम् अदृष्टसदृशप्रजम् न मामवति सद्वीपा रत्नसूरपि मेदिनी। उत्तमम्। सत्यामूर्ति भगिनी वदतु। किन्तु वध्वां तवैतस्याम् अदृष्टसदृशप्रजां न मामवति सद्वीपा रत्नसूरपि मेदिनी। पुनः एकवारं वदतु। क्षम्यताम्। किन्तु वध्वां तवैतस्याम् अदृष्टसदृशप्रजां न मामवति सद्वीपा रत्नसूरपि मेदिनी। यदा वयम् उच्चारणं एक निमिषं गिरिजा भगिनी, एक निमिषम्, अहम् आह्वयामि, चिन्ता मास्तु। किन्तु वध्वान्तवेतस्यां, वध्वान् यदा अनुस्वारः अस्ति तर्हि नकार उच्चारणं करणीयम्, यतोहि तस्य तकारः अस्ति अनन्तरम्। एतेन किन्तु वध्वान्तवेतस्याम् अदृष्टसदृशः प्रजम्। ओके। वदतु किन्तु एकवारं। वध्वान्तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। उत्तमम्। कृष्णप्रिया भगिनी। नमस्कारः महोदय। स्वागतं। किन्तु वध्वान्तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। रीटा भगिनी। किन्तु वध्वान्तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। उत्तमं। भवानी महोदय। नमस्ते। किन्तु बद्धान् तथैनास्ति। किन्तु बद्धान् तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। उत्तमं। केयूर महोदय। नमस्कार महोदय। किन्तु वध्वान्तवेतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। किन्तु वध्वान्तवेतस्याम् अदृष्टसदृशप्रजम्। Here there is no yati, right? Tasyam, this is for our understanding. But when you are speaking, you are doing the parayanam, Kintu vadvantave tasyam adrushta sadrushah prajam. Tasyam, we know, tasyam adrushta. Parantu tasya madrushta sadrushah prajam. This is how we pronounce. Okay? Unnecessary yati we are not supposed to put in between the shloka. Manorama Bhagini. किन्तु वध्वान्तवेतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी। उत्तमम्। अन्य कोऽपि वक्तुमिच्छति? पद्मावती भगिनी। किन्तु वध्वान्तवैतस्याम् अदृष्टसदृशप्रजं न मामवति सद्वीपा रत्नसूरपि मेदिनी. So if you are taking a pause, yes, Kintu vadvan tavetasyam. So if you are taking a pause, then only you say tasyam. If you are not taking a pause, then tavetasya madrushta sadrushah prajam. Yeah, correct. Okay. Tari padachhedah viprunotu idanim kopi drashtva na vaktavyam. पदच्छेदः का विवृणोति? कृष्णप्रिया भगिनी प्रयत्नं करोति वा?
आं Unmute महोदय, करोतु, हाँ। आं महोदय। किन्तु वन्द्वां बन्ध्वां नास्ति। वध्वां क्षम्यतां वध्वां तव एतस्याम् उत्तमम्। अदृष्ट सदृश समस्तपदमस्ति अदृष्टसदृशप्रजम्। अदृष्टसदृशप्रजं न माम् इति माम् अवति सद्वीपा रत्नसूः अपि मेदिनी। उत्तमम्। इदानीं सन्धिविषये वदतु। सन्धि तव वध्वां तव एतस्य तव अधिकम् एतस्य तवै तस्यां गुणसन्धि अस्ति। तव न न न तव प्लस अन्य कोऽपि मा वदेयुः कृपया। तव प्लस एतस्यां गुणसन्धिः कदा भवेत्? यदा अकारः आकारः अस्ति अनन्तरम् इक् वर्णाः सन्ति। इ उ ऋ रे। अस्तु, तर्हि इदानीं तु इक् वर्णः नास्ति, ए अस्ति। ए अस्ति। वृद्धिसन्धि वा? वृद्धिरैचि वृद्धिरात्। वृद्धिसन्धि तस्यां प्लस अदृष्टसदृशप्रजं सवर्णदीर्घसन्धि। कुत्र? तस्याम् अधिकम् अदृष्ट संयोगः एव। संयोग सवर्णदीर्घ नास्ति। न माम् अवति तत्रापि संयोगमस्ति। सद्वीपा रत्नसूः प्लस अपि अधिकम् अपि रत्नसूः अधिकम् अपि विसर्गस्य रेफः। उत्तमम्। देन् तव अधिकम् एतस्यां वृद्धिसन्धिः रत्नसूः अधिकम् अपि विसर्गस्य रेफादेशः। अवगन्तुं शक्नुवन्ति खलु सर्वे? वृद्धिरादेच् प्रथममेव सूत्रमस्ति पाणिनेः अष्टाध्याय्यां प्रथमैव सूत्रं वृद्धिरादेच्। वृद्धिः आत् एच् प्रत्याहार मध्ये ये वर्णाः सन्ति आ ऐ औ। रकार अस्ति चेत् आर्, लकार अस्ति चेत् अल्। वृद्धिरादेच्। So if you say any word ending in I, au, you can say that it is an vruddhi sangyaka varna. Even a is a vruddhi sangyaka varna. Sometimes depending on the situation. सामान्यार्थः पठतु कृपया कृष्ण भगिनी। महोदय, हे गुरो भवतः कृपया अविच्छिन्ना सम्पत्तिः अस्ति चेदपि मम पत्न्यां सुदक्षिणायां सन्ततेः अभावेन अखण्डं अपि साम्राज्यं सन्तोषेण अनुभवितुं न शक्नोमि। उत्तमम्। केवल महोदय भावार्थं पठतु कृपया। वसिष्ठस्य आश्रमं प्रति आगमनस्य कारणं दिलीपः कथयति। गुरो भवत्कृपया विपत्तयः मां न बाधन्ते। अविच्छिन्नाः सम्पदः मे सन्ति तथापि सन्तानश्रिया अभावेन
राज्यश्रीः रत्नादिसम्पदयः च मां नैव तोषयन्ति। सर्वरत्नेभ्यः पुत्ररत्नमेव श्लाघ्यम् इति सूचितम्। अवगन्तुं शक्नुवन्ति वा खलु सर्वे? महोदय अविच्छिन्नाः कंटिन्यूअस विदाउट एनी ब्रेक। भवतः आशीर्वादेन मम सम्पतः वृद्धि एव भवति, न्यूनी न भवति, कदापि अविच्छिन्नाः भवन्ति। श्लाघ्यम् इत्यर्थे किं भवान्? श्लाघनीय, प्रेजवर्दी, प्रेजवर्दी, which is किसी को आदर करने के योग्य, जिसको बोलते हैं ना, योग्यता। इफ समवन इज डूइंग, कोई जो काम अच्छा करता है तो उसको हम लोग को क्या बोलना चाहिए उसको? हाँ, श्लाघनीय, प्रशंसति, प्रेजवर्दी, दैट्स व्हाट आई सेड, प्रेजवर्दी। प्रशंसा करते हैं जिसकी, वो। वसिष्ठस्य आश्रमं प्रति आगमनस्य कारणम् इदानीं वदति। मम राज्ये सर्वं कुशलं अस्ति, पञ्चभिः श्लोकैः स वदति। सर्वमेव भवतः आशीर्वादेनैव वयं प्राप्नुमः, परन्तु मम अत्र आगमनस्य कारणं किं? मम पुत्रः अथवा सन्ततिः नास्ति। अनेन इदानीम् इतोपि सम्पत्तिः अस्ति, तथापि अहं ताः सम्पदः न अनुभोक्तुं शक्नोमि इति स वदति। मैं उसका भोग नहीं कर सकता। इतनी संपत्ति है मेरे पास, इतना बड़ा राज्य है मेरे पास, रत्न को धारण करने वाली पृथ्वी है, उसका मैं राजा हूं, फिर भी मुझे वो आनंद नहीं मिलता क्योंकि मेरे पास संतति नहीं है। संतति का सुख सबसे बड़ा माना गया है। संतति है तो सब है, संतति नहीं है तो कुछ भी नहीं है। यहाँ संतति का मतलब होता है अच्छी संतति, जो सुपुत्र बोलते हैं हम लोग, वो सुपुत्र सुपुत्री वा। आंग्ल भाषायां वदतु रक्षा भगिनी। But even the sovereignty of the whole earth with all its islands through the yielder of the precious products does not please me, who have not seen a worthy offspring born of this your daughter-in-law. तव स्नुषायाम मम सदृशी प्रजा मया न दृष्टा. So he's not saying that I don't have a son. He's saying that your daughter-in-law doesn't have a son, and he doesn't ask the son for himself or his kingdom. We'll study in the later shlokas that he doesn't ask anything for himself nor his kingdom. Everything he asked for his purvajas. We'll come to it on the next shloka. अन्वयार्थं वयं पश्यामः. किन्तु तथात्वेऽपि, एतावत् पर्यन्तं यत् कथितं तथापि इतोपि किञ्चित् अस्ति यत् मया कर्तव्यं. तव भवतः वसिष्ठस्य एतस्यां मध्वां अस्यां स्नुषायां सुदक्षिणायाम् अदृष्ट सदृश प्रजं माम्. कीदृशं माम्? अदृष्ट सदृश प्रजम् इत्युक्ते न दृष्टा अदृष्टा अदृष्टा सदृशी प्रजा येन सह, अदृष्टा सदृशी प्रजा येन सह अदृष्ट सदृश प्रजः तम प्रजम्.
The person who has not seen his similar offspring from her wife. सद्वीपा द्वीपैः सह वर्तमाना वर्तते इति रत्नसुः अपि रत्नानाम् उत्पादयित्री अपि रत्नगर्भा रत्नदा मेदिनी भूमिः वसुमती न अवति न प्रीणाति न तोषयति does not please me. अवगम्यते वा? अस्मिन् सन्देहः अस्ति वा? महोदय एकवार अदृष्ट सदृश प्रजम इति शब्दम् अदृष्टा न दृष्टा इत्युक्ते अदृष्टा अदृष्टा मया सदृशी प्रजा न दृष्टा कुत्र न दृष्टा तव वध्वाम् तादृशम् अहं माम् सम्पत्ति न रोचते मह्यं न रोचते इति. The person who has not seen a progeny like him in his wife. Here he is asking, telling the Vasishta that your daughter-in-law, in your daughter-in-law, I have not seen a progeny like me. And that is the reason I am unable to find happiness in spite of all the wealth I have. अवगच्छति वा? आं महोदय. वाक्यविश्लेषणं विभक्तिं वयं पश्यामः. अवति इति क्रियापदं का अवति अथवा न अवति यदा नकारस्य नञ् अर्थः अस्ति चेत् क्रियापदेन सह वर्तते तर्हि न अवति मेदिनी न अवति. कीदृशी मेदिनी? सद्वीपा. पुनः कीदृशी? रत्नसुः. कम न अवति? मां न अवति. कीदृशं माम्? अदृष्ट सदृश प्रजं मां न अवति. षष्ठी तव. कुत्र न अवति? तव एतस्यां वध्वां न अवति. अत्र अव्ययानि अस्ति न किन्तु अपि. So we get to know the अन्वयः from वाक्य विश्लेषणम् only. Right? का न अवति? मेदिनी न अवति. Okay? कीदृशी मेदिनी? सद्वीपा. पुनः कीदृशी? रत्नसुः. कम न अवति? मां न अवति. कीदृशं माम्? अदृष्ट सदृश प्रजं मां न अवति. कुत्र न अवति? एतस्यां. पुनः कीदृशम्? एतस्यां वध्वां. कस्य वध्वां? तव वध्वां. इत्युक्ते सम्पूर्णम् अन्वयः भवति. इदानीं चित्रं द्रष्टुं शक्नुवन्ति वा सर्वे? आम्. अवति पश्यतु. किन्तु वध्वां तव एतस्यां अदृष्ट सदृश प्रजं मां न अवति इत्युक्ते मेदिनी. अत्र मेदिनी इति क्रियाकर्ता अस्ति. कीदृशी मेदिनी? सद्वीपा रत्नसुः अपि. So even the land or the bhumi filled with jewels and having many islands, it is not giving me pleasure because I don't have the pleasure of the santati. I don't have the wealth of a santati. अत्र आकांक्षाक्रमः पश्यतु. न अवति. का न अवति? मेदिनी. कीदृशी मेदिनी? सद्वीपा. पुनः कीदृशी मेदिनी? रत्नसुः. कम न अवति? मां न अवति. कीदृशं माम्? अदृष्ट सदृश प्रजं. कस्याम्? एतस्यां. कीदृश्याम्? एतस्यां वध्वां. कस्यां? कस्य वध्वां?
तव वध्वाम्। वधू इकारांत स्त्रीलिंग शब्द, तत्र सप्तमी। किंतु तव एतस्यां वध्वाम् अदृष्ट सदृशं प्रजं मां सद्वीपा रत्नसुः अपि मेदिनी न अवति। अंडरस्टूड एवरीवन? संदेहः अस्ति खलु वा न? अत्र पदविवरणं पश्यामः। समासश्च किन्तु अव्ययम्। वयं साधारणरूपेण न जानीमः किन्तु शब्दस्य उपयोगं वारं वारं कुर्मः, परन्तु पदमिदं समस्तपदमस्ति, द्वन्द्वसमासः पदम्। किञ्च तु च इति द्वन्द्वसमासः। किन्तु किं मकारस्य अनुस्वारः भवति, अनन्तरं तस्य नकारः भवति। यदा तकारः आगच्छति चेत् अनुस्वारस्य नकारः भवति, परसवर्णसन्धिः। किन्तु किञ्च तु च इति द्वन्द्वसमासः। वध्वाम् ऊकारान्त वधू शब्दः स्त्रीलिंग सप्तमी विभक्ति एकवचनम्। तव दकारांत स्त्रीलिंग शब्द सर्वनाम युष्मत् शब्दः षष्ठी विभक्ति एकवचनम्। इदानीं मया उक्तं बहुवारम् अदृष्ट सदृश प्रजं विज्ञापयतु। कोऽपि प्रयत्नं करोतु। अदृष्ट सदृश प्रजम् अस्य विभागः व्याकरण अंशः कथं करणीयः? अहं वदामि वा महोदय? प्रयत्नं अदृष्ट सदृश प्रजा So if you are taking adrishta sadrishta prajam, there are two or more involved, right? Two or more padani involved. So we will take two at a time. Oh, astu. Adrishtam नपुंसकलिङ्गम् अस्ति। प्रजा इति शब्दः अस्ति। प्रजा आकारान्त अदृष्टं भवेत् वा? We take one thing at a time. अदृष्टा न दृष्टा इति अदृष्टा, नय तत्पुरुष समास। अदृष्टा सदृशा प्रजा। सदृशा न भवेत्, सदृशी। सदृशी, ओके। अदृष्टा आकारान्त स्त्री। I am not asking. See, first you tell the vigrah. कथं विग्रह करणीयः? विग्रहवाक्यं वा? आम् आम्। अदृष्टा सदृशी, अदृष्टा सदृशी प्रजा प्रजा येन सह तं द्वितीया विभक्तौ। यदा प्रजा इति शब्द अकारान्त भवति बहुव्रीहि समासे, तत्र अ इति ह्रस्व भवति। अस्तु अस्तु। रक्षा भगिनी न श्रूयते, किंचित पुनः एकवारं वदतु। यहाँ प्रजम क्यों लिखा है? अदृष्टम सदृश। ये जो बहुव्रीहि समास होता है, जहाँ आकारांत होता है, उसको टच प्रत्यय होकर के वो अकारांत हो जाता है, उसको ह्रस्व आदेश होता है। ह्रस्व आदेश होता है। हाँ, इसमें सुंदरी भार्या यस्य सह सुंदर भार्यः, जिसकी भार्या सुंदर है, लेकिन वो क्या है? सुंदर भार्यः। वो सुंदर नहीं है, उसकी भार्या सुंदर है, वो सुंदर भार्यः। ठीक है, तो अकारांत सुंदरः भार्यः नहीं, सुंदर भार्यः। सुंदरः भार्य नहीं, विग्रह वाक्य मैंने नहीं बोला। सुंदरी भार्या यस्य सह सुंदर भार्यः। जब स्त्रीलिंग में होता है तो उसका पुल्लिंग होता है, और पुल्लिंग होने के बाद में जैसे तत्पुरुष में भी होता है और बहुव्रीहि में भी होता है। यदि महान शब्द है तो उसका भी पुल्लिंगवत होगा, तकारांत का आकारांत हो जाएगा, आ हो जाएगा, आत्वम भवति।
महती सेना, सपोज करो महती सेना है तो उसको हम लोग क्या बोलेंगे, महासेना। महती सेना, महासेना, समस्त पदम होगा महासेना। जो महत शब्द है महती, उसका तकार, तकार का आ हो गया, तो वो आ है, वो ह जो है आकार के साथ में वो जुड़ गया और महासेना हुआ। ठीक है, ये समास का विषय है। पश्यतु, अदृष्टा न दृष्टा नैय तत्पुरुष समासः। अदृष्टा सदृशी प्रजा येन सह अदृष्ट सदृश प्रजः तम बहुव्रीहि समासः। अकारांत अदृष्ट सदृश प्रज शब्द पुल्लिंग द्वितीया एकवचन। So now we have been doing the samasa for almost 6-7 months. तो थोड़ा बहुत आपको नॉलेज में आना चाहिए कैसे कैसे समास होते हैं। न अव्ययम, माम, तकारांत स्त्रीलिंग शब्द, सर्वनाम शब्द, अस्मत् शब्द, द्वितीय एकवचनम, अवति, अव, रक्षणा, अव जो क्रियापद, जो धातु है, इसके बहुत सारे अर्थ हैं। रक्षण, कांति, प्रीति, इसका जो एक अर्थ जो यहाँ पर फिट होता है वो है प्रीणाति अथवा तोषयति। धातु हो कर्तरि लट लकार प्रथम पुरुष परस्मैपदी रूपम एक वचन। न प्रीणाति न अवति। अस्तु, अवगच्छन्ति वा सर्वे? सद्वीपा द्वीपैः सह वर्तमाना अथवा द्वीपैः सह वर्तते इति सह पूर्वपद बहुव्रीहि समासः। आकारांत स्त्री सद्वीपा इति शब्द प्रथमा विभक्तौ एकवचन। रत्नसूः, रत्नानि सूयते इति सुप्रसवे इति धातोः क्विप् प्रत्ययः। रत्नसूः, उकारांत रत्नसु दीर्घ उकारांत शब्द स्त्री प्रथमा एकवचन। अपि अव्ययम मेदिनी, ईकारांत स्त्री प्रथमा एकवचनम। मेदः विगर और एनर्जी, फर्टिलिटी, अस्याः अस्ति इति। सो एंड अथवा मेदः विद्यते यस्याम, डिपेंडिंग, इनि प्रत्ययांत रूपम। मेद प्लस इनि प्लस इत्युक्ते मेदिन प्लस निष् प्रत्यय मेदिनी। दिस इज, जो निष् प्रत्यय देखते हैं वो स्त्री प्रत्यय है और जो इनि प्रत्यय है वो स्टैंडर्ड प्रत्यय है। इसमें आप पुल्लिंग शब्द भी बना सकते हैं। जो पुल्लिंग होगा तो मेदिन शब्द होगा और स्त्रीलिंग है तो मेदिनी हुआ। ये स्त्री प्रत्यय हम लोग ने जोड़ा। Sorry, how do you pronounce that? Dish. निश, Nish. क ख ग घ ङ, Oh, ish. Okay. निश। Nish. Yeah. Thank you. इसमें कोई किसी को संदेह है? हाँ, फिर एक बार श्लोक का पारायण करते हैं। किंतु वध्वान्तवेतस्यामदृष्ट सदृश प्रजम न मामवति सद्वीपा रत्नसूरपि मेदिनी। तर्हि अनन्तरं श्लोकं प्रति गच्छामः। षट्षष्टितमः श्लोकः। पितॄणाम् अतृप्तिम् अशङ्कमानः दिलीपः आह इत्युक्ते वदति। मत्तः परं मम अनन्तरं मम सन्ततिः यदा न भवति चेत् मम अनन्तरं मम पितृभ्यः कोऽपि कथं वा भोक्तुं वा पातुं स्वधा दास्यति इति सः चिन्तयति। नूनं मत्तः परं वंशः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः। नूनं मत्तः परं वंशः पिण्डविच्छेददर्शिनः
न प्रकामभुज श्राद्धे स्वधा संग्रह तत्पराः नूनं मत्तः परं वंश्यः पिंड विच्छेद दर्शिनः न प्रकामभुज श्राद्धे स्वधा संग्रह तत्पराः निश्चयेन मम अनन्तरं मम वंशः मम पितरः मम वंशे जाताः पिंड विच्छेद दर्शिनः यत्र ममानन्तरं तत्र पिंडं कोऽपि तस्मै न ददाति अतः पिंडस्य विच्छेदनं भवति तत् विच्छेदनं द्रष्टुम् अर्हन्ति ते दृशाः शीलं येषां ते पिंड विच्छेददर्शिनः ते प्रकामभुजः यावत् इच्छा न भोक्तुं शक्यते ते यदा वयं कुत्रापि भोजे वयं आमन्त्रितः भवामः तर्हि यथा मनसि आगच्छति वयं खादामः खलु प्रकामभुजः वयं भवामः अहम् एतदपि खादामि परन्तु यदा वयं जानीमः तत् मम इतोपि अधिकं कदाचित् भोक्तुं न प्राप्नोमि किमपि भोजनं न भवेत् अतः वयं किं कुर्मः यदि निर्धनाः सन्ति साधारणतया किञ्चित् खादन्ति किञ्चित् सङ्ग्रहणं कुर्वन्ति आपत्काले कदाचित् न भोक्तुं प्राप्नुमः इति धिया ते सङ्ग्रहणं कुर्वन्ति अतः मम पितरः अपि तादृशाः भवेयुः अतः मत्परं मम अनन्तरं कोऽपि पिण्डदानं न कुर्युः मम सन्ततिः नास्ति न भवति अतः मम अनन्तरं पिण्डदानमपि न भवति तर्हि मम पितरः कदाचित् न किमपि खादनं भोजनं प्राप्नुयात् अनन्तरं ते सङ्ग्रहणं कुर्वन्ति किञ्चित् खादन्ति किञ्चित् सङ्ग्रहन्ति तादृशं मम पितरः भवेयुः इति सः चिन्तयति नूनं मत्तः परं वंशः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः का वदति अहं वदामि हाँ दक्षा भगिनी वदतु नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः तथा संग्रह तत्पराः उत्तम कृष्णप्रिया भगिनी नूनन्मत्तः परं वंश्याः पुनः एकवारं नूनन्मत्तः किमर्थं नूनन् तत्र तु मकारः विद्यते खलु तकार तवर्ग तु नास्ति अस्ति महोदय नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः मत्तः परम् अत्र विसर्गस्य उपध्मानीय मत्तः परं परं वंश्याः अनुनासिक वकारस्य उच्चारणं परं वंश्याः नूनं मत्तः परं वंश्याः रीता भगिनी हाँ नूनं मत्तः परं वंशः इदानीं रीता भगिनी गायति शृणोतु कथं सा गायति गायतु रीता भगिनी नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः उत्तमम् उत्तमम् अवगन्तुं शक्नुवन्ति वा सर्वे वारं वारम् अहं वदामि यत् कथम् उच्चारणं करणीयं भवानी महोदय भवान् वदतु नूनं मत्तः
परं वंश्या पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः। उत्तमं। पद्मावती भगिनी। आं महोदय। पद्मावती भगिनी द्वे भगिन्यः स्तः। उपुलुरि पद्मावती भगिनी एव वदतु, अनन्तरम् उपुलुरि भगिनी वदति। नूनं मत्तः परं नूनं मत्तः परं वंश्याश्च पिण्डविच्छेददर्शनः दर्शिनः न प्रकारमभुजश्रान्ते। रकार नास्ति, रेफा नास्ति। प्रकाम न प्रकामभुजश्रान्ते स्वधा संग्रह तत्पराः। न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः। अस्तु, इदानीम् उपुलुरि भगिनी वदतु। आमां महोदय, प्रथमं क्षमां याचे, वीडियो उद्घाटयितुं न शक्नोमि। न आवश्यकता नास्ति। यदा मम सर्वदा निवेदनं भविष्यति यदा सम्भवति चेत् उद्घाटयन्तु, नास्ति चेत् चिन्ता मास्तु। आमां महोदय। दिलीपः आह न्यूनं मत्तः परं वंशाः। पुनः एकवारं महोदय, पुनः एकवारं। आमां महोदय। पितॄणाम् आवश्यकं श्लोकमेव वदतु। अस्तु महोदय। नूनं मत्तः परं वंशाः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः। पुनः एकवारं वदतु। आं महोदय। न्यूनं नास्ति, आदौ एव भगिनी उक्तवती न्यूनं नास्ति, नूनं। अहं नूनं न क्षम्यतां महोदय। नूनं मत्तः परं वंशाः पिण्डविच्छेददर्शिनः न प्रकामभुजश्राद्धे स्वधा संग्रह तत्पराः। उत्तमं। शनैः वदतु, दोषाः न्यूनाः भवेयुः। आमां, प्रथमवारम् अहं रघुवंशं चिन्ता मास्तु। अस्माकं जान्युवारि मासतः अयं वर्गः आरब्धः। 8 मासानि कदाचित् जातानि, मध्ये 1 मासानन्तरं मया न पाठितम्। इदानीं का पठति? कृष्णप्रिया भगिनी भवती उक्तवती खलु? आं महोदय, उक्तवती। मनोरमा भगिनी। आं महोदय। नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे न प्रकाशभुजः श्राद्धे प्रकाश नास्ति भगिनी, न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः। स्वधायाः संग्रहणं, स्वधा संग्रहं, तस्तेषु तत्पराः। स्वधा संग्रह तत्पराः। धन्यवादः। अस्तु, केवल महोदय वक्तुम् इच्छति वा? पिण्ड वश्य उच्चारो भवति। वश्य कंटिन्यूअस यदि वक्तुम् इच्छति चेत् निश्चयेन करणीयं। यदि भवति चेत् न कर्तुं शक्नोति। नूनं मत्तः परवंश्याः पिण्डविच्छेददर्शिनः, मया यति स्वीकृता।
नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः अस्मिन् यतिः नास्ति। केवल महोदय भवान् वदतु। नूनं मत्तः परं आदौ तु श्लोकं वक्तव्यम्। श्लोक ओके। नूनं मत्तः परं वंशा पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः। उत्तमम्। न प्रकामभुजश्राद्धे, न प्रकामभुजश्राद्धे, भुजश्राद्धे विसर्गस्य सकारादेशः। इदानीं पदविच्छेदं कुरु। नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः। उत्तमम्। सन्धिविषये किमपि वक्तुमिच्छति? अहं वदामि। आम्, सन्धिविषये मत्तः परं विसर्ग उपद्मानीय परं अनुनासिक अनुस्वार वंश्या पिंड विच्छेद दर्शिन उपद्मानीय अगेन उपद्मानीय न प्रकाम भुजः श्राद्धे स्वधा। आई थिंक दैट्स इट। या मत्तः अधिकं परं विसर्गस्य उपद्मानीयः, वंश्याः अधिकं पिण्ड विसर्गस्य उपद्मानीयः। सामान्यार्थः पुत्रस्य अभावात् ममानन्तरं मम पितरः पिण्डविच्छेद विचारयन्तः पिण्डसंग्रहे निरताः निश्चयेन अल्पमेव खादन्ति, पर्याप्तं भोजनं न कुर्वन्ति इति अर्थः। अस्तु। मम अनन्तरं पुत्रभावात् अस्मत्पूर्वजाः श्राद्धे पिण्डदानविच्छेदम् उत्प्रेक्षमाणाः आशङ्कमाणाः पर्याप्तभोजिनः न भवेयुः। पर्याप्तं भोजनं न भवेत् इति चिंतया सह न खादन्ति। हम लोग बोलते हैं भरपेट नहीं खाते, थोड़ा बचा के रखेंगे। दिलीपाय पुत्रस्य अभावात् दिलीपस्य अनन्तरं पितृणा कृते कः पिण्डदानं कुर्यात् इति पितरः विचारयन्तः निश्चयेन अल्पमेव भोजनं कुर्वन्तः सन्ति। थोड़ा थोड़ा बचा के खाते थे और आगे काम आएगा बोल करके संग्रह कर सकते हैं, ऐसा वो दिलीप सोचता है। यथा निर्धनाः आपद्धनं संग्रहणन्ति तथैव एते अस्मद्वंश्याः पितृभोजस्य संग्रहे लग्नाः सन्तः यथेच्छं न भुञ्जुः। अग्रे खादितुं किमपि न भवति इति विचारं कुर्वन्तः पितरः यथेष्टं भोजनं न कृतवन्तः इति। अवगच्छन्ति वा अस्य अर्थः? सन्देहः नास्ति खलु? महोदय, व्हाट इज उत्प्रेक्षमाणाः? आशंकमानाः, शंका करते हुए, कदाच शायद नहीं खाएंगे, ऐसा हमारी शंका है, मेरी उत्प्रेक्षा है। यदेच्छं न भुजयुः, यदेच्छं यावत् इच्छा भोक्तुं न शक्नुवन्ति ते। यथा मम इच्छा अस्ति अहं चतस्रः रोटिकां खादामि, परन्तु अहं न भोक्तुं शक्नोमि। रोटिकाम् अत्र खादामि, अनन्तरं पुनः किञ्चित् सङ्ग्रहणं करोमि इति धिया ते सर्वं प्रकामभोजिनः न भवेयुः इति दिलीपः वदति। अवगन्तुं शक्यते वा पद्मावती भगिनी? आम् महोदय। इंग्लिश कोऽपि वदतु। अहं वदामि।
सत्यमूर्ति विजय आपकी Surely my departed ancestors, foreseeing the cessation of obsequies, that is, funeral-related offerings, after my death, must not have been eating their fill at the Shraddha ceremony, being intent upon storing up the offerings for future use. So they are not eating. They might not be eating so that the stomach is filled, but they are saving something to be used in future. In case we not get any food or in that Swadha in future, because Dilipa is not having any son, so who will do the Shraddha karma? So we'll not be getting either water or food something, so we'll store it for the future use. So Dilipa is doing that utpreksha, ashanka, that they might not do it. Anvayartha mattah param mama anantaram, mat param, after me. Pinda vichcheda darshinaha, pindadana vichchedasya darshanakankshinah. So pindadana yada diyate tasya vichchedanam bhavati. Te drashtum शीलम येषाम ते पिंडदर्शिनः. They will be used to seeing the pinda vichcheda. After me, there will be no offering to them. So that for them, they will be like pinda vichcheda darshina. The pindasya vichchedana bhavati. Te tat drashtu kamaha te bhaveyuhu. Iti sah vadati. Pinda praptehe abhavam pashyantah. So they will not be getting any food, and that being in that frame of mind. Vanshyaha, vanshodbhavaha, mama kulinaha, kulajaha, pitaraha, swadha sangrahat paraha santah, pitrubhujyasya sangrahe samlagnaha. So what we have offered, swadha, is they will be collecting it rather than eating it. So what we offer to God is called swaha, Agni swaha, whatever, Varunaya swaha. But when we do the offering to the Pitaram, so it is always swadha. Pitrubhya swadha. Sorry, is it just a linguistic difference or does it have a meaning in that, swadha and swaha? No, we don't use it. Swaha is for पवित्र काम जिसे बोलते हैं, पवित्र काम के लिए ये है. और किसी को देखिए, और जैसे स्वस्ति भी है, प्रजाभ्य स्वस्ति, प्रजा का कल्याण हो. ये सब ऑलरेडी यूज्ड, इसके साथ में रिलेटेड है. जो कोई यदि ब्राह्मण है और अपने तर्पण किए होंगे, जिसके अपनी जनेऊ है, यदि आप शुभ काम करते हैं, जो जनोई अपने बायां कंधे से दाहिना कंधे तक आप हैं, जब आप अशोच काम करते हैं, जैसे पिंडदान करते हैं, तो चेंज हो जाएगी, जनोई उल्टी लगानी पड़ेगी आपको. तो ये, और जब तर्पण भी करते हैं तो ऐसे नहीं करेंगे, ऐसे करेंगे. सो थोड़ा बहुत इसमें डिफरेंस हो जाता है हम लोग की प्रक्रिया. अशोच हम लोग बोलते हैं, शुभ कार्य नहीं बोलते हैं. अशुभ तो नहीं बोलेंगे, हमारे पितर ही हैं, लेकिन शास्त्र में इसको डिफाइन किया गया, ऐसे करना है. श्राद्धे पितृकार्ये प्रकाम भुजः पर्याप्त भोजिनः यथेष्टं भोजनम्, ईटिंग टिल सैटिस्फाइड. प्रकाम भोजिनः नूनम न भवन्ति, निश्चयेन न भवन्ति. नूनम इत्युक्ते निश्चयेन न भवन्ति. भवन्ति इति अस्माभिः स्वीक्रियते. अस्माभिः इति भवन्ति इति क्रियापदम् अस्माभिः अध्याहर्तव्यम्. क्रियापदं सन्ति अथवा भवन्ति अध्याह्रियते विभक्तौ. प्रथमा विभक्तौ वंश्याः पिण्डविच्छेददर्शिनः प्रकामभुजः
स्वधा संग्रह तत्पराः. So these are all three are the visheshana of vanshyaha. कीदृशाः वंश्याः पिण्डविच्छेददर्शिनः पुनः प्रकामभुजः पुनः स्वधा संग्रह तत्पराः. सप्तमी कुत्र अथवा कदा श्राद्धे अव्यानि नूनं मत्तः. साधारण रूपेण पंचमी अर्थे तसिल प्रत्यय भवति मत्तः. वयं अस्माकं संभाषण शिबिरेषु तसिल प्रत्ययस्य योजनं कुर्मः पंचमी विभक्तेः स्थाने. मत्तः तसिल प्रत्ययान्त शब्दः परं न. अस्तु, अवगम्यते वा? अवगन्तुं शक्नुवन्ति सर्वे? Modi, Vanshya, is it plural? And what is the Pratipadikam? Vanshya. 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 And this is plural of that? Plural? हाँ, वंश्याः. रामः रामाः तादृशं. वंश्य वंश्याः. वंश्याः स्त्रीलिंगे अपि भवेत्, परन्तु साधारणरूपेण if we don't define any स्त्रीलिंग then it will be taken as a masculine only. अस्तु, सन्ति इति अस्माभिः अध्याह्रियते. किं सन्ति अथवा के सन्ति? वंश्याः. कीदृशाः वंश्याः? पिण्डविच्छेददर्शिनः वंश्याः. पुनः कीदृशाः? स्वधा संग्रह तत्पराः. कुत्र? श्राद्धे. प्रकामभुजः कर्तुसमान अधिकारणं. कीदृशाः? प्रकामभुजः न भवन्ति इति न सन्ति इति अर्थः. के न भवन्ति? प्रकामभुजः न भवन्ति. कीदृशाः? मत्त परं वंश्याः. पुनः कीदृशाः? पिण्डविच्छेददर्शिनः. कुत्र? श्राद्धे. कथं भूताः सन्तः? स्वधा संग्रह तत्पराः. Because they were busy in saving for the future use. They will not be eating the meal fully satisfied at the time of the bhojanam अथवा स्वधा यदा दीयते तस्मिन् समये. अन्वयः मत्तः परं पिण्डविच्छेददर्शिनः वंश्याः स्वधा संग्रह तत्पराः सन्तः श्राद्धे प्रकामभुजः नूनं न भवन्ति. निश्चयेन न भवन्ति. यथेष्टं भोक्तुं न शक्यन्ते इति. व्याकरणंशः पठामः. नूनं निश्चयेन इत्यर्थे अव्ययम्. मत्तः पंचम्यार्थे तसिल प्रत्यय अव्ययम्. मत् तथा तसिल. तसिलस्य तस् इति अवशिष्यते. सकारस्य ऋत्व भवति. तत् अनन्तरं विसर्गादेशः भवति. तः इति. परम् अव्ययम्. प्रो इति धातो अम् इति प्रत्ययः परम्. वंश्याः वंशे भवाः. वंश्याः तद्धितवृत्ति. वंश प्लस यत् अकारान्त पुल्लिंग प्रथमा बहुवचनं. तद्धितान्त शब्दः पिण्डविच्छेददर्शिनः. पिण्डस्य विच्छेदः पिण्डविच्छेदः षष्ठी तत्पुरुष समासः. पिण्डविच्छेदं द्रष्टुं शीलं येषां ते. उपपद समासः. कुत्वृत्ति च. नकारान्त पिण्डविच्छेददर्शिन् इति शब्दः पुल्लिंग प्रथमा बहुवचनं. न अव्ययं निषेधे. प्रकामभुजः प्रकामं भुञ्जन्ति इति. प्रकामं प्रगतं कामम् इति प्रकामं. प्रादिसमासः. यावत् इच्छा यावत् कामना भवति तावत् भोक्तुम् इच्छन्ति इति यथा इप्सितम्. प्रकामभुज इति प्रातिपदिकं. जकारान्त पुल्लिंग प्रथमा बहुवचनं. प्रकामभुज. स्वधा संग्रह तत्पराः. कोऽपि वदतु. स्वधा संग्रह तत्पराः. कृष्णप्रिया भगिनी प्रयत्नं करोति वा? स्वधा संग्रह तत्पराः.
अहं प्रयत्नं करोमि महोदय। अस्तु पद्मावती उपलरी भगिनी करोतु। स्वधा संग्रह तत्पराः, स्वधायाः संग्रह तत्पराः। षष्ठी तत्पुरुष समासः महोदय। एकमेव समासः अस्ति वा? संग्रह तत्पराः। संग्रहे अन्य कोऽपि मा तत्रापि एकमस्ति षष्ठी तत्पुरुषः। अनन्तरं स्वधायाः संग्रह तत्पुरुष समासः। षष्ठी तत्पुरुष अस्ति। संग्रह तत्पराः इत्युक्ते संग्रहे तत्पराः महोदय। संग्रहे तत्पराः येषां ते बहुव्रीहि वा? किं केन संग्रहे तत्परः एव। यदा प्रथमा विभक्तौ भवति तत्र बहुव्रीहि न आगच्छति तर्हि येषां ते न करणीयम्। क्षम्यतां महोदय, प्रमादः, त्रुटिः अभवत्। संग्रहे तत्पराः अत्र सप्तमी तत्पुरुषः अस्ति। उत्तमं, धन्यवादः। स्वधा संग्रह तत्पराः, स्वधायाः संग्रह, स्वधा संग्रह षष्ठी तत्पुरुष, स्वधा संग्रहे तत्पराः सप्तमी तत्पुरुष। अकारान्त स्वधा संग्रह तत्पर शब्दः पुल्लिंग प्रथमा बहुवचनम्। अवगन्तुं शक्यते वा? अस्मिन् कोऽपि सन्देहः नास्ति वा? महोदय मया महोदय सदा शब्दः एकवचने प्रथमा विभक्तौ अस्ति चेत् अन्य कोऽपि समासः न आगच्छति वा? न एवं नास्ति। तत्पुरुष एव वा? यदा कर्ता अस्ति, प्रथमा विभक्तौ अस्ति, तर्हि तत्पुरुष एव भवेत्। यदा भाले नेत्रम् अथवा नेत्रौ यस्य सः, अत्र when we are using यस्य सः, so then it is a बहुव्रीहि समास। पीतम् अम्बरं यस्य सः, पीताम्बरः। But when we are defining पीतम् अम्बरं, so it will be कर्मधारय। So we are not, when it is in a prathama vibhakti, we should not do a bahuvri samasa. Yah sah na bhavati tatra. Because we are always defining a third person who having some qualification. धन्यवादः। अस्तु, अग्रिमं श्लोकं स्वीकुर्मः। पितॄणाम् अतृप्तिम् आशङ्कमानः दीपः आह। आह इति उक्तवान्। ब्रूहि वक्तायां वाचि इति धातोः प्रथम पुरुष एकवचने इति रूपम् आह। मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते। मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते। एकवारं पुनः। मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते। अत्र दिलीपः अनन्तरम् आदौ अर्थं ज्ञापयामि, अनन्तरं सर्वे वदेयुः। अस्मिन् श्लोके दिलीपः किं वदति? यदा अहं पिण्डदानं करोमि तस्मिन् समये जलमपि अहं समर्पणं करोमि। यदा जलं समर्पणं करोमि तथा पितरः हस्ताभ्यां स्वीकुर्वन्ति। परन्तु यदा हस्ताभ्यां स्वीकुर्वन्ति तस्मिन् समये तेषां मनसि खेदः भवति, मनस्तापः भवति। अतः यदा वयं स्वीकुर्मः तर्हि दीर्घनिश्वासः त्यजन्ति, नासिकायाः दीर्घनिश्वासः त्यजन्ति।
तदा निश्वासेषु वायोः किञ्चित् उष्णं भवति तस्मात् वायुना उष्णीभूय जलं ते पिबन्ति. So what he's trying to say is they pitara, they know that I will not be getting any jalam after Dilipa. So when his jalam, when is offered by him, Dilipa, they take it in hand and they are like that. They are taking a deep nishvasa in the thought that they might not be getting in the future. And by that nishvasa, that water held in their hand will become little bit hotter. And they are drinking that little bit hot water. So they are very sad because they will not be getting any water after Dilipa. So wow, Dilipa is trying to establish that I don't want the sun for myself, but for my Pitra. I don't want anything for me or my kingdom, but my Pitrunam is more important to me than my Devarunam. We'll again come to that shloka next time. Matparam durlabham matva nunamavarjitam maya payah purvaisvanishvasaihi kaboshnam upabhujyate. Rita Bhagini vadatu. मत्परन्दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैस्वनिश्वासैः कवोष्णमुपभुज्यते. उत्तमम्. भवानी महोदय, भवान् वदतु. मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते. पुनः वदामि. मत्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते. अहं वदामि. विजया भगिनी वदतु. मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैस्वानिश्वासैः कवोष्णमुपभुज्यते. मत्परं दुर्लभं मत्वा मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैस्वनिश्वासैः कवोष्णमुपभुज्यते. उत्तमम्. मनोरमा भगिनी, सिद्धा अस्ति वा? मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैस्वनिश्वासैः कवोष्णमुपभुज्यते. उत्तमम्. कृष्णप्रिया भगिनी. मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते. उत्तमम्. केवल महोदय, भवान् वदतु. मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयःपूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते. उत्तमम्. दक्षा भगिनी. वदतु. Can I mention some digression? In ventilator, for patients, we use a filter where we use patient's own moisture for the next breath. And this is what is reflected here. Yeah. So the Kalidas has anticipated it about 1,000 years back. Yeah, many years ago. Yeah. Fascinating. Daksha Bhagini. वदतु. मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वस्वनिश्वासैः
कवोष्णमुपभुज्यते। इदानीं पदच्छेदं करोतु। मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते। संधिः संधि मत्परम अनुस्वार संधि मत्परम दुर्लभम अनुस्वार संधि मत्वा नूनम नूनम आवर्जितम केवल संयोगम अस्ति मया विसर्गपयः विसर्गस्य उपद्मान्यः पूर्वे विसर्गस्य नास्ति पूर्वैः विसर्गस्य स्वकार आदेश भवति पुनः स्वनिः विसर्गस्य सकार आदेश भवति श्वासैः विसर्ग केवलं विसर्ग अस्ति विसर्गस्य जीवामूल्य अस्ति जीवामूल्य कवोष्णम् उपभुज्यते। उत्तमम्। मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते। पयः अधिकं पूर्वैः विसर्गस्य उपद्मानीयः श्वासैः अधिकं कवोष्णं विसर्गस्य जिह्वामूलीय। सामान्यार्थ पुत्रस्य अभावात् मम अनन्तरं पितृजनाः स्वस्य दुःखनिश्वासैः मया दत्तं जलं किंचित् उष्णीकृत्य पिबन्ति नूनम्। निश्चयेन पिबन्ति। निश्वासः मनसा संतापः भवति चेत् निश्वासः अपि दीर्घः भवेयुः। तथा किंचित् उष्णमपि भवेयुः। अतः अत्रापि दिलीपः शङ्कमानः अस्ति यत् कदाचित् मम पितरः तादृशं चिन्तयन्ति अत मत्परं कोऽपि तेभ्यः जलं वा पयः वा ददाति इति। मम मरणानन्तरं मम अभावेन मया पूर्वं दत्तं जलमेव स्वस्य श्वासोच्छ्वासैः ईषत् उष्णीकृत्य पिबेयुः। कवोष्णं लिटिल बिट ईषत् उष्णीकृत्य पिबेयुः। पुत्रभावात् पितरः नूनं दुःखतप्ताः भवेयुः। निश्चयेन दुःखेन तप्ताः भवेयुः। मम अनन्तरं पितॄणां कृते जलं दातुं कोऽपि नास्ति। अतः मया दत्तं जलम् एव किंचित् किंचित् रक्षित्वा पिबेयुः। तस्मात् मया विसृज्यमानस्य तोयस्य पानसमये तेषां निश्वासितैः तत्तोयम् ईषत् उष्णं सञ्जायेत इत्यम् आशङ्के। मम शङ्का अस्ति कदाचित् एतादृशं भवेत्। मम अनन्तरं कोऽपि तस्मै वा तेभ्यः जलं दद्यात् इति। अर्थः अवगम्यते वा? Certainly the libation of water, a ritual, as we say in the Shraddha, the libation
ritual of pouring water as an offering to a deity or a spirit or in memory of the dead, offered by me is drunk, rendered lukewarm with their size by my forefathers, thinking that it would be difficult to obtain after my death. So they will not be getting any more water, and in that fear, they are absolutely, they are storing their water, and whatever the water they have in their hands, it becomes little bit warm because of their dirgha nishvasaha. Padapadartham nat param madanantaram mama marananta anantaram. Durlabham dushprapam praptum durlabham dushkaram. Matva Nyatva Maya Dilipena Avarjitam Tattam Payaha Jalam Purvaihi Purvajaihi Swanishvasaihi Dukkajaihi Atmanaha Mukhamarutaihi Mukhamarutaihi Mukhasya Marutaha Taihi Swashochvasaihi Marutata Pavan Mukhamarutaihi Mukhasya Marutaha Mukhamarutaha Taihi Kavoshnam Ishat Ushnam Yatha Sat Tatha. थोड़ा गर्म हो वैसे किंचित उष्णम, little bit warmer. So is it kava plus ushnam? Yes, kava plus ushnam. It is a kava there is are two ishat. meaning. Kava is ushna in this context. It is little hot, and kavoshnam also means something bad. Kavoshnam kava kusamasa bhavati. धन्यवादः. नूनम निश्चयेन उपभुज्यते पीयते स्वीक्रियते. वाक्य विश्लेषण विभक्तिश्च. क्रियापदम उपभुज्यते, विभक्तिः प्रथमा विभक्तौ आवर्जितं पयः कवोष्णं, द्वितीया दुर्लभं, तृतीया मया श्वनिश्वासैः पूर्वैः, अव्ययानि मत्वा मत्परं नूनम्. अस्मिन् शंका अस्ति वा कापि? न. महोदय, एकः सन्देहः पृच्छामि वा? वदतु. पृच्छतु. आं महोदय, भावार्थे मरणान्तरं लिखितमस्ति. तत्र मरणान्तरं मरणानन्तरं सममेव वा इति मम सन्देहः. आमां समानम्. अहं चिन्तितवती अन्तरं मीन्स् इन् बिट्वीन् एण्ड् अनन्तरं मीन्स् आफ्टर्. सो सन्देहम् आगच्छत्. नकार स्थापयामि वा? समम् अस्ति तर्हि केवलं ज्ञातुम् अहं पृच्छामि. चिन्ता मास्तु. धन्यवादः. मम दोषाः भवेत्, चिन्ता मास्तु. न अहम् इति न चिन्तयामि. चेत् कृपया सूचयतु. टङ्कणदोषाः भवेयुः. मम उद्देशं तद् नास्ति, परन्तु उद्देश्यं नास्ति. वयं सर्वे पठामः खलु. मम दोषाः अपि टङ्कणदोषाः अपि भवेयुः. यदि भवन्तः एव यावत् न ज्ञापयति तर्हि ममापि दोषाः कथमहं तस्य निवारणं करोमि. यदा अहम् एतत् PDF गणे स्थापयामि, यदि गणे अन्य कोऽपि अन्य कस्मै प्रेषयति, तत्र मम दोषः अपि भवति. सर्वे चिन्तयति कीदृशः शिक्षकः अयं, दोषाः कुर्वन्ति, अन्यान् दोषपूर्ण संस्कृतं पाठयति. अतः यदा कुत्रापि मम एतादृश टङ्कणदोषः मनसि भवन्तः सर्वे पश्यन्ति चेत् निश्चयेन वक्तव्यम्. अहं गुरुः नास्मि खलु. भवतः सदृश एव अहमपि छात्रः एव. भवद्भिः सह अहमपि पठामि इति मनसि स्थापयतु. अस्तु, अत्र आकाङ्क्षाक्रमः पश्यामः.
नूनम उपभुज्यते। किम उपभुज्यते? पयः जलम। कीदृशं पयः? आवर्जितं। यथा मया दत्तं जलं केन आवर्जितं? मया आवर्जितं पयः उपभुज्यते। नूनम इत्युक्ते निश्चयेन। कीदृशं पयः? कवोष्णं। कैः कर्णैः। तत्र कारणं किं? तत्र उष्णीकृत्य पिबन्ति इति। श्वनिश्वासैः। श्वनिश्वासैः उष्णी भवति इति। कैः उपभुज्यते? पूर्वैः पूर्वजैः। किं कृत्वा? इति मत्वा। किमिति मत्वा? दुर्लभम् इति दुष्प्रापम् इति मत्वा उष्णीकृत्य स्वनिश्वासैः उष्णीकृत्य जलं पिबेयुः। कदा दुर्लभं भवति इति? मत्परं, मम मरणानन्तरम्। अस्तु, आकांक्षाक्रमः। मत्परं दुर्लभं मत्वा मया आवर्जितं पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते नूनम्। निश्चयेन किञ्चित् उष्णीकृत्य उपभुज्यते इति वदति दिलीपः। आवर्जित कैसे भवान? स्थापितं, दत्तं, मया दत्तं जलं, मया दत्तं जलं। अत्र पूर्वस्मिन् श्लोके अपि अस्माभिः पठितं खलु। हवि आवर्जितं, त्वया आवर्जितं हविः पुनः वृष्टिमाध्यमेन भूमौ पतति इति पूर्वस्मिन् श्लोके अपि आसीत्। मत्परं, मत्तः परं पंचमी तत्पुरुष समास अव्ययं भवति। दुर्लभम अकारांत नपुंसकलिंग द्वितीय विभक्तौ एकवचनम्। मत्वा त्वांत शब्दः अतः अव्ययं भवति। मन ज्ञाने इति धातोः त्वा प्रत्ययः। यदा त्वा प्रत्ययः ल्यप् प्रत्ययः तुमन् प्रत्ययः भवति चेत् अव्ययं भवति। नूनं निश्चयेन अव्ययम्। आवर्जितम् आंग इति उपसर्गेण सह वृज इति धातोः णिच् प्रत्ययः तथा क्र प्रत्ययः। आंग वृज णिच् कृत आवर्जितम्। आवर्जित इति शब्द भवति। आवर्जित। यदा णिच् प्रत्यय वयं योजयामः तर्हि वृज भवति वर्जि इति भवति। आवर्जितम् अकारांत नपुंसकलिंग प्रथमा एकवचनम्। मया दकारांत अस्मद् स्त्रीलिंग सर्वनाम शब्दः तृतीया विभक्तौ एकवचनम्। पयः सकारांत पयस् इति शब्दः नपुंसकलिंग प्रथमा एकवचनम्। पूर्वैः सकारांत पूर्व शब्दः तृतीया बहुवचनम्। स्वनिश्वासैः स्वस्य निश्वासाः तैः षष्ठी तत्पुरुषः। अत्र पश्यतु, स्वस्य निश्वासः ये है यः अथवा तेः अस्माभिः न लिखितं खलु। षष्ठी तत्पुरुष सामान्य डायरेक्ट सामान्य तत्पुरुष समास एव। स्वनिश्वासः येषां ते अस्माभिः न लिखितम् अत्र। स्वस्य निश्वासाः तैः षष्ठी तत्पुरुष। अकारांत पुल्लिंग तृतीया बहुवचनम्। कवोष्णम। यहाँ पर had we referred to the पूर्वज in this case, we could have referred to as a bahuvrihi samasa. But here we are referring to the nishwasa only. By what it has been become hot? By the nishwasa, hot, warm breath. But the person who are having hot breath, then it will become a bahuvrihi samasa. कवोष्णम अकारांत नपुंसकलिंग कवोष्ण शब्दः प्रथमा एकवचनम्। कुत्सितम् उष्णम् कुसमासः अपि भवति। ईशत् उष्णं वा, little bit hot, this also can be meant
और कुत्सितम उष्णम कुसमासः। उपभुज्यते उप इति उपसर्गेण सह भुज पालन अभ्याव पालनाभ्यवहारयोः भोजनम् इति धातोः कर्मणि लटि प्रथम पुरुष आत्मनेपदी रूपम्। उपभुज्यते भुज्यते कर्मणि लट् लकारे प्रथम पुरुष आत्मनेपदी एकवचनम्। अस्तु, अस्मिन् कोऽपि सन्देहः अस्ति वा? एकः सन्देहः अस्ति। दकारान्त अस्मत् त्रि सर्वनाम इत्यर्थे किं त्रिषु भवान्? लिङ्गेषु समान, त्रिषु लिङ्गेषु समान। त्रिषु भवती लिङ्गेषु अपि वदति चरिति मम वक्तुं शक्नोति, अहम् इति वदामि तर्हि मम एव भवति। तत्र लिङ्गपरिवर्तनं न भवति, त्रिषु लिङ्गेषु समान त्रिषु लिङ्गेषु समान इति त्रिलिङ्गी शब्दः। अन्य कोऽपि सन्देहः? अस्तु, नास्ति चेत् वयं कक्षायाः समापनं कुर्मः। सन्देहः अस्ति वा? सन्देहः नास्ति महोदय। अहं न PDF इत्यादयः न प्राप्तुं शक्नोमि। मया न स्थापितम्। एक प्रथमश्लोकात् आरभ्य 30तमश्लोकपर्यन्तं मया स्थापितं पूर्वम्। इदानीं मया एतावत्पर्यन्तं न स्थापितं। यदा समाप्तं भवति तर्हि एव स्थापयामि। अहं तत्र नास्ति, अहं चिन्तयामि मया अपि योजितुं शक्यते वा? निश्चयेन। कूलं गणे नास्ति वा? भवान् कुतः आगच्छति? न जानामि अहम्। अनन्तरम् आगतवान्। अस्तु, कूलं गणे अस्ति खलु भवान्? न महोदय। तर्हि कुत्र लिङ्क् प्राप्नोति? विजया भगिनी दत्तवती। मम दूरवाणी संख्या अस्ति वा भवतः समीपे? न जानामि महोदय, किञ्चित् तदपि गणे अस्ति। भवान् गणे अस्ति वा? नास्ति। गणे नास्मि महोदय। संस्कृतकूलं गणे नास्ति। पूर्वम् आसीत्, बहु पूर्वं, यदा भवान् कोविदकक्षायां पाठयति स्म तदा। एक कार्यं कुरु, मम दूरवाणी संख्यां स्वीकरोतु, अनन्तरं मह्यम् एकं सन्देशं प्रेषयतु, अहं भवन्तं योजयामि। 98301 60017 60017। पुनः वदामि वा? 98301 6017 60017। मह्यं सन्देशं प्रेषयतु, अहं गणे स्थापयिष्यामि। धन्यवादः। अन्य कोऽपि सन्देहः वा प्रश्नः अस्ति? अस्तु, तर्हि